क्षत्रस्य जोनिरसिक्षत्रस्य नाभिरसि मात्वा हिग्गुंसीन्मा हिग्गुंसीः निखसादधृतव्रतो वरुणः पस्यास्वा साम्राज्याय सुक्रतुः मृत्योः पाहि विद्योत्पाहि देवस्यत्वा सवितुः परसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अश्विनोर्भैखज्येन तेजसे ब्रह्मवर्चसायाभिषिञ्चामि सरस्वत्यै भैखज्येन वीर्जा यान्नाद्यायाभिषिञ्चामीन्द्रस्येन्द्रियेण बलाय श्रियै जशसेभिषिञ्चामि कौशिकतमोऽसिकसमयित्वा कायत्वा सुश्लोकसुमङ्गलसत्यराजन् शिरो मे श्रीर्जशो मुखान्तविखिः केशाश्च श्मश्रूणि राजा मे प्राणो अमृतज्ञ सम्राट् चक्षुर्विराट् श्रोत्रम् जिह्वा मे भद्रं वाङ्महो मनो मन्युः स्वराड्भामः मोदाः प्रमोदा अङ्गुलीरङ्गानि मित्रं मे सहः बाहू मे बलमिन्द्रियज्ञ हस्तौ मे कर्मवीर्यम् आत्मा क्षत्रमुरो मम पृष्टिर्मे राष्ट्रमुदरमग्नु सौग्रीवाश्च श्रोणी ऊरु अर्तनी जानुनि वृषो मेऽङ्गानि सर्वतः नाभिर्मे चित्तं विज्ञानं वायुर्मे पचितिर्भासत आनन्दनन्दावाण्डौ मे भगः सौभाग्यं पसः जङ्घाभ्यां पद्भ्यां धर्मोऽस्मि विशिराजा प्रतिष्ठितः प्रतिक्षत्रे प्रतिष्ठामि राष्ट्रे प्रत्यश्वे प्रतिष्ठामि गोखु प्रत्यङ्गे प्रतिष्ठाम्यात्मन् प्रतिप्राणे प्रतिष्ठामि पुष्टे प्रतिद्यावा पृथिव्योः प्रतिष्ठामि जज्ञे त्रया देवा एकादशत्रयस्त्रिगुंषाः सुराधसः बृहस्पति पुरोहिता देवस्य सवितुः सवे देवा देवैरवन्तु मा प्रथमा द्वितीयैर्द्वितीयास्तृतीयैस्तृतीयाः सत्येन सत्यञ्जज्ञेन जज्ञो जजुर्भिर्जजुगुंखि सामभिः सामाञ्जृग्भिर्चः पुरोनुवाक्याभिः पुरोनुवाक्या जाज्याभिर्जाज्या बखट्कारैर्बखट्कारा आहुतिभिराहुतयो मे कामान् समर्थयन्तु भूः स्वाहा लोमान् प्रयतिर्ममत्वं आनतिरागतिः माग्गुंसम् उपनतिर्बसवस्थिमज्जाम आनतिः यद्देवा देवहेडनन्देवा सश्चक्रेमाभयम् अग्निर्मा तस्मादेन सोऽभिषवान्मुञ्चत्वग्गुंहसः जदि दिवा जदि नक्तमेनाग्गुंसि चक्रेमाभयम्
वायुर्मा तस्मादेन सोऽभ्यशवान्मुञ्चत्वग्मुहसः यदि जाग्रद् यदि स्वप्न एनाग्गुंसि चक्रेमाभ्ययम् सूर्यो मा तस्मादेन सोऽभ्यशवान्मुञ्चत्वग्मुहसः यद्ग्रामे यदरण्ये यत्सभायां यदिन्द्रिये यच्छूद्रे यदर्जे यदेनश्चक्रेमाभ्ययं यदेकस्याधिधर्माणि तस्यावयजनमसि यदापो अग्न्या इति वरुणेति शपामहे ततो वरुणनो मुञ्च अवभृतानि चुम्पुणानि चेरुरसिनि चुम्पुणः अवदेवैर्देवकृतमेनो यक्ष्यवमर्त्यैर्मर्त्यकृतं पुरुरावणो देवरिखस्पाहि समुद्रे ते हृदयमप्स्वन्तः सन्तवाब्धिषन्तवोखधीरुतापः सुमित्रिया न आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोस्मान् द्वेष्टिजञ्जभयन् द्विक्मः द्रुपदादिवमुमुचानः स्विन्नः स्नातो मलादिव पूतं पवित्रेणेवाज्यमापः शुन्धन्तु मैनसः उद्वयन्तमसस्पर्शवाः पश्यन्त उत्तरम् देवं देवतरा सूर्यमगन्मज्योतिरुत्तमम् अपो अद्यान्नवचारि खग्गुरसेन समसृक्ष्महि पयसवा नग्न आगमन्तम् सग्गु सृजवर्चसा प्रजया च धनेन च एधोस्येधिखि महि समिदसि तेजो मयि धेहि समाववर्ति पृथिवी समुखाः समुसूर्जः समुद्विश्वमिदं जगत् वैश्वानर्ज्योतिर्भूयासं विभून्कामान् व्यश्नवै भूः स्वाहा अभ्यादधामि समिधमग्ने व्रतपते त्वयि व्रतं च श्रद्धां चोपैमीन्धे त्वा दीक्षितो अहम् यत्र ब्रह्म च क्षत्रं च सम्यं चौचरतः सः तल्लोकं पुण्यं प्रतिनेखं यत्र देवाः सहाग्निना यत्रेन्द्रशब्बायुष्य सम्यं चौचरतः सः तल्लोकं पुण्यं प्रतिनेखं यत्र सेदिर्न विद्यते अग्मुषुनाते अग्मुषुः पृच्छ्यतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युतः सिञ्चन्ति परिखिञ्चन्ति उत्सिञ्चन्ति पुनन्ति च सुरायै बभ्रवै मदे किन्तवो वदति किन्तवः धानावन्तं करं भिणमपूपवन्तमुक्थिनम् इन्द्रप्रातर्जुखसवनः बृहदिन्द्राय गायतमरुतो वृत्रहन्तमम्
येन ज्योतिरजनयन्नृता वृद्धो देवं देवाय जागृति अध्वर्जो अद्रिभिः सुतग्गुं सोमं पवित्र आनय पुनाहीन्द्राय पातवे जो भूतानामधिपतिर्जस्मिल्लोका अधिश्रिताः ज ईशे महतो महांस्तेन गृह्णामि तवामहं मयि गृह्णामि तवामहम् उपयाम गृहीतोऽस्य श्विभ्यान्तवा सरस्वत्यै त्वेन्द्राय तवा सुतराम्ण एकतेजो नीरश्विभ्यान्तवा सरस्वत्यै त्वेन्द्राय तवा सुतराम्णे प्राणपामे अपानपाश्चक्षुःपाः श्रोत्रपाश्च वाचो मे वृषभेखजो मनसो सिद्धिलायकः अश्विना क्रेतस्य ते सरस्वती क्रेतस्येन्द्रेण सुतराम्णा क्रेतस्य उपहूतस्य भक्षयामि समिद्ध इन्द्र उखसामनीके पुरोरुचा पूर्वकृद्वा वृधानाः त्रिभिर्देवैस्त्रिगुंशता वज्रबाहुर्जघानवृतरं विदुरो बवार नराशगुंसः प्रतिशूरो मीमानस्तनूनपात् प्रतियज्ञस्य धाम गोभिर्भपावान्मधुना समञ्जन् हिरण्यैश्चन्द्री जजति प्रचेताः ईडितो देवैर्हरिवाहु अभिष्टिराजुभानो हविखा श्रद्धमानः पुरन्दरो गोत्रभिद्वज्रबाहुरायातु जत्न्यमुपनो जुखाणः जुखाणो बर्हिरे हरिवान्न इन्द्रः प्राचीनगुंसीदत्प्रदिशा पृथिव्याः उर्प्रथाः प्रथमानगुंस्यो नमादित्यैरक्तं वसुभिः सजोखाः इन्द्रन्दुरः कवक्यो धावमानाब्रेखाणञ्जन्तु जनयः सुपत्नीः द्वारो देवीरभितो विशरयन्ताग्मुसुवीराब्धीरं प्रथमानामहुभिः मुखासानक्ता बृहति बृहन्तं पयसवती सुदुघे शूरमिन्द्रम् तन्तुन्ततं पेशसा संवयन्ति देवानां देवं जजतः सुरुक्मे दैव्यामिमानामनुखः पुत्राहोताराविन्द्रं प्रथमा सुवाच मूर्धन्यज्ञस्य मधुना दधाना प्राचीनं ज्योतिरेहविखाभ्रेधातः तिस्रो देवीरेहविखा वर्धमाना इन्द्रञ्जुखाणा जनयो न पत्नीः अच्छिन्नन्तन्तुं पयसा सरस्वतीडा देवी भारती विश्वतूर्तिः त्वष्टा दधच्छुखममिन्द्राय वृष्णे पाको चिष्टुर्जशसे पुरूणि
वृखा जजन्वृखणम् भूरिरेता मूर्धन्यज्ञस्य समानक्तु देवान्न वनस्पतिरवसृष्टो न पाशैस्तमन्या समञ्जञ्छमिता न देवाः इन्द्रस्य हव्यैर्जठरम् प्रेणानः स्वदाति यज्ञम् मधुना घृतेन स्तोकानामिन्दुम् परतिशूर इन्द्रो वृखायमानो वृखभस्तुराखाट घृतपृखा मनसा मोदमानाः स्वाहा देवा अमृतामादयन्ताम् आयात्विन्द्रो वस उपन इह स्तुतः सधमादस्तु शूरः बावृधानस्तविखीर्जस्य पूर्वीर्द्यौर्नक्षत्रमभिभूतिपुख्यात आन इन्द्रो दूरादान आसादभिष्टिकृदवसे जासदुग्रः ओज्येष्ठेभिर्नृपतिर्वज्रबाहुः सङ्गे समत्सु तुर्बाणिः कृतान्यून्न आन इन्द्रो हरिभिर्जातवच्छार्वाचीनो वसे राधसे च तिष्ठाति वज्रीमघवाब्धिरक्षीमञ्जन्यमनुनो वाजसातौ त्रातारमिन्द्रमवितारमिन्द्रग्ं हवे हवे सुहवग्ं शूरमिन्द्रम् भयामि शक्रम् पुरुहूतमिन्द्रग्गुसवस्तिनो मघवा धात्विन्द्रः इन्द्रः सुत्रामास्ववां अवोभिः सुमृडीको भवतु विश्ववेदाः बाधतान् द्वेखो अभयङ्करणोतु सुवीर्यस्य पतयः स्याम तस्य भयग्ं सुमतौ जज्ञीयस्यापि भद्रे सौ मनसे स्याम स सुत्रामास्ववां इन्द्रो अस्मे आराच्यद्वेखाः सानुतर्जुयोतु आमन्द्रैरिन्द्रहरिभिर्जाहि मयूररोमभिः मात्वा केचिन्नियमन्विन्नपाशिनोति धन्वे वतां इह एवेदिन्द्रम् प्रेखणम् वज्रबाहुम् वसिष्ठासो अभ्यर्चन्ति अर्कैः सनस्तुतो वीरवद्धातु गोमद्यूयम् पात स्वस्तिभिः सदा नः समिद्धो अग्निरश्विना तप्तो घर्मो विराट्सुतः दुहे धेनुः सरस्वती सोमग्ं शुक्रमिहेन्द्रियम् तनूपाभिखजासुतेष्विनो भा सरस्वती मध्वारजाग्ंसीन्द्रियमिन्द्राय पथिभिर्वहान्न इन्द्रायेन्दुग्ं सरस्वती नाराशग्ं सेनानग्नहुम्मा अधातामश्विना मधुभेखजम्भिखजासुते आजुह्वाना सरस्वतीन्द्रायेन्द्रियाणि वीर्यम् इडाभिरश्विना विखग्ं समूर्जग्ं सग्ंरयिन्दधुः अश्विना नमुचेः सुतग्ं सोमग्ं शुक्रम् परिसृता
सरस्वती तमा भारद्वारेहि खेन्द्राय पातवे कावखियो नव्यजसवती रश्मिभ्यान्न दूरो दिशाः इन्द्रो नरोदसी उभे दुहे कामान् सरस्वती उखासा नक्तामश्विना दिवेन्द्रगुंसायमिन्द्रियैः सञ्जानाने सुपेशसा समञ्जाते सरस्वत्या पातन्नो अश्विना दिवा पाहि नक्तगुं सरस्वती देव्या होताराभिखजा पातमिन्द्रगुं सचासुते तिसरस्त्रेधा सरस्वती अश्विना भारतीडा तीव्रम् परिसृता सोममिन्द्राय सुखुर्मदम् अश्विना भेखजम् मधुभेखजन्नः सरस्वती इन्द्रे त्वष्टा जशः रूपमधुः सुते ऋतुथेन्द्रो वनस्पतिः शशमानः परिसृता कीलालमश्विभ्याम् मधुदुहे धेनुः सरस्वती गोभिर्नसो ममश्विनामासरेण परिसृता समधातगुं सरस्वत्या स्वाहेन्द्रे सुतं मधु अश्विना हविरिन्द्रियन्नमुचेर्धिया सरस्वती आशुक्रमासुराद्वसुमघमिन्द्राय जभ्रिरे जामश्विना सरस्वती हविखेन्द्रमवर्धयन् सबिभेदबलम् मघन्नमुचावासुरे स च दमिन्द्रम् पशवः स चाश्विनो भा सरस्वती दधाना अभ्यनुखतः विखाजज्ञ इन्द्रियैः इन्द्र इन्द्रियम् दधुः सविता वरुणो भगः ससुत्रामाह विखपतिर्जमानाय सशत सविता वरुणो दधति यजमानाय दाशुखे आदत्तनमुचेर्वसुसूत्रामा बलमिन्द्रियम् वरुणः क्षत्रमिन्द्रियम् भगेन सविता श्रियम् सुत्रामा जशसा बलम् दधाना जज्ञमाशत अश्विना गोभिरिन्द्रियमश्वेभिर्वीर्यम् बलम् हविखेन्द्रगुं सरस्वती जजमानमवर्धयन् तानासत्या सुपेशसा हिरण्यवर्तनी नरा सरस्वती हविक्मतीन्द्रकर्मसु नोवत ताभिखजासु कर्मणा सा सुदुघा सरस्वती सवृत्रः शतक्रतुरिन्द्राय यदधुरिन्द्रियम् जुवग्मुसुरा ममश्विना नमुचावासुरे स च विपिपानाः सरस्वतीन्द्रम् कर्म स्वावत पुत्रपिपानाः सरस्वतीन्द्रम् कर्म स्वावत पुत्रमिव पितरावश्विनो भेन्द्रावतुः काव्यैर्दग्मुसनाभिः
यत्सुरामं पियपिबाह शचीभिः सरस्वती तवा मघवन्नाभिष्णक यस्मिन्नश्वा स रेखभा स उक्षणो वशामेखा अवसृष्टा स आहुताः कीलालपे सोमपृष्ठाय वेधसे हृदामतिं जनय चारुमग्नये आहाव्यग्ने हविरास्येते सृचीवघृताञ्चम्वीव सोमः वाजसनिगूरयिमस्मे सुवीरं प्रशस्तन्धे हि यशसं बृहन्तम् अश्विना तेजसा चक्षुः प्राणेन सरस्वतीभिर्जम् वाचेन्द्रो बलेनेन्द्राय दधुरिन्द्रियम् गोमादुखुणा सत्याश्वावद्या तमश्विना वर्तिरुद्रा नृपाज्यम् न यत्परो नान्तर आदधरे खद्वरे खण्डवसु दुः शग्गुंसोमर्त्यो रिपुः तान आवोढमश्विना रयिं पिशङ्गसन्दृशम् धृष्ण्या बरिवो विदम् पावकानः सरस्वती वाजे भृग्वाजिनीवती जज्ञां वष्टुधिया वसुः चोदयत्रीषु नृतानाञ्चेतन्ति सुमतीनाम् जज्ञां दधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति इन्द्राया हि चित्रभानो सुता इमे तवायवः अन्वीभिस्तना पूता सह इन्द्राया हि धिये खितो विप्रजूताः सुतावतः उपब्रह्माणि बाघतः इन्द्राया हि तुजान उपब्रह्माणि हरिवः सुते दधिखवानशनः अश्विना पिबतां मधु सरस्वत्या सजोखसा इन्द्रः सुत्रामावृत्रः जुखान्ताग्मुसोम्यं मधु ॐ